ब्रह्मपुत्रनि वसवनेषु शकुंससि स्वस्ति नः शकुने अस्तु कर्मकरिष्यमाणः ददातु दर्गत्वेन गौर्यादिषोडशमातृ ब्राह्मे सप्तमात्रगा पूजनं च करिष्यमाणस्तदातु दर्गत्वेन विवाहाख्यं कर्मकरिष्यमाणस्तदातु दर्गत्वेन तदातु शुद्ध्यर्थं वृद्ध्यर्थं शान्त्यर्थं अभ्युदयार्थं च कर्मणोपचारं करिष्यामि। ओम लंबोदराय नमः, ओम विकटाय नमः, ओम विघ्नराजाय नमः, ओम गणाधिपाय नमः, ओम धूमकेतवे नमः, ओम गणाध्यक्षाय नमः, ओम बालचंद्राय आमेयं त्रिवर्तसंयुक्तं वह्निनायोजितं मया प्राणमङ्गलं देवं त्रैलोक्यनिविनामः देवं प्रेच्छामि देवाय परमयाश्रयं पुरुषं जगतो अभिप्रदज्ञाय कालमोच्येतधातनाय चक्षसे शिवतमोरशस्तस्य भाजयते हनः शरीरमादरः अरङ्गमामभोजस्य क्षयाय जन्मथा आपो जनयथा जनः वर्णाश्रुतयप्पावकायासु यागः कस्य भोजास्मिन्नः अग्नेयागच्छन्दधिरि वृणीमहे सूर्यो न दिवस्पातु वातो अन्तरिक्षात्